महेशमानसा। अनाकलित सादृश्य चुबुक श्रीविराजिता। कामेश बद्ध माङ्गल्य सूत्रशोभित कन्धरा। कनकाङ्गद केयूर कमनीय भुजान्विता। रत्नग्रैवेय चिन्ताकलोल मुक्ता फलान्विता। कामेश्वर प्रेम रत्न मणि प्रतिपणस्तनी। नाभ्यालवाल रोमालि लता फलकुचद्वयी। लक्ष्य रोमलताधारता समुन्नेय मध्यमा। स्तनभारदलन्मध्य पट्टबन्धवलित्रया। अरुणारुण कौसुम्भ वस्त्रभास्वत्कटीतटी। रत्नकिङ्किणिकारम्य रशनादामभूषिता। कामेश ज्ञात सौभाग्य माधवोरुद्वयान्विता। माणिक्यमकुटाकार जानुद्वय विराजिता। इन्द्रगोपपरिक्षिप्त स्मरतूणा भजङ्घिका। गूढगुल्फा कूर्मपृष्ठा जयिष्णु प्रपदान्विता। नखदीधिति सञ्छन्न नमज्जनतमो गुणा। पदद्वय प्रभाजाल पराकृत सरोरुहा। शिञ्जानमणिमञ्जीर मण्डित श्रीपदाम्बुजा। मराली मन्दगमना महालावण्यशेवधिः। सर्वारुणा नवद्याङ्गी सर्वाभरणभूषिता। शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा। सुमेरुमध्य शृङ्गस्था श्रीमन्नगरनायिका। चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता। महापद्माटवी संस्था कदम्बवनवासिनी। सुधासागर मध्यस्था कामाक्षी कामदायिनी। देवर्षिगण सङ्घात।